श्रीनारायणगुरुदेवेन अरुविपुरग्रामे शिवलिङ्गप्रतिष्ठावेलायां देवालयभित्तौ कैरळ्यां लिखितं सुभाषितं संस्कृतभाषया अनूद्यते। जातिभेदं मतद्वेषं विना यत्र जनाः समे सोदरत्वेन वर्तन्ते मातृकास्थानमप्यदः। पदच्छेदः अप्यदः अपि अधिकम् अधः। अन्वयः अर्थः यत्र यस्मिन् स्थले समे सर्वे जनाः लोकाः जातिभेदं विविधां जातिचिन्तां मतद्वेषम् अपि विना धर्मविद्वेषम् अपि विना सोदरत्वेन सहोदरभावेन वर्तन्ते भवन्ति। अतः इदं मातृकास्थानम् आदर्शस्थानं भवति अस्ति। सारांशः यत्र सर्वे जनाः जातिचिन्तां धर्मविद्वेषं च विना वसन्ति सोऽयमाश्रमः मातृकास्थानं भवति।